नमस्सर्वेभ्यः सुस्सायं च। अद्य अनुमानप्रमाणं पठामः। यत्र यत्र धूमः तत्र तत्र अग्निः इति साहचर्यनियमः व्याप्तिः। व्याप्यस्य पर्वतादिवृत्तित्वं पक्षधर्मता। अनुमानं द्विविधं, स्वार्थं परार्थं च। स्वार्थानुमानं तत्र स्वार्थं स्वानुमिति हेतुः, तथा हि स्वयमेव भूयो दर्शनेन यत्र यत्र धूमः तत्र तत्र अग्निः इति महानसादौ व्याप्तिं गृहीत्वा पर्वतसमीपं गतः तद्गते च अग्नौ सन्दिहानः पर्वते धूमं पश्यन् व्याप्तिं स्मरति। यत्र यत्र धूमः तत्र तत्र अग्निः इति। तदनन्तरं वह्निव्याप्य धूमवान् अयं पर्वतः इति ज्ञानम् उत्पद्यते। अयमेव लिङ्गपरामर्शः इत्युच्यते। तस्मात् पर्वतः वह्निमान् इति ज्ञानम् अनुमितिः उत्पद्यते। तदेतत् स्वार्थानुमानं। परार्थानुमानं यत्तु स्वयं धूमात् अग्निम् अनुमाय परं प्रतिबोधयितुं पञ्चावयववाक्यं प्रयुज्यते तत्परार्थानुमानं। यथा पर्वतः वह्निमान् धूमवत्वात्, यो यो धूमवान् स वह्निमान्। यथा महानसं तथा च अयं, तस्मात् तथा इति। अनेन प्रतिपादितात् लिङ्गात् परः अपि अग्निं प्रतिपद्यते। पञ्चावयवाः प्रतिज्ञाहेतु उदाहरण उपनय निगमनानि पञ्चावयवाः। पर्वतः वह्निमान् इति प्रतिज्ञा, धूमवत्वात् इति हेतुः, यो यो धूमवान् स वह्निमान् इति उदाहरणं। तथा च अयम् इति उपनयः, तस्मात् तथा इति निगमनं। स्वार्थानुमिति परार्थानुमित्योः करणं। स्वार्थानुमिति परार्थानुमित्योः लिङ्गपरामर्शः एव करणं। तस्मात् लिङ्गपरामर्शः अनुमानम्। लिङ्गभेदाः। लिङ्गं त्रिविधम्, अन्वयव्यतिरेकी, केवलान्वयी, केवलव्यतिरेकी चेति। अन्वयेन व्यतिरेकेण च व्याप्तिमत् अन्वयव्यतिरेकी। यथा वह्नौ साध्ये धूमवत्वं, यत्र धूमः तत्र अग्निः। यथा महानसम् इति अन्वयव्याप्तिः। यत्र वह्निः नास्ति तत्र धूमः अपि नास्ति। यथा ह्रदः इति व्यतिरेकव्याप्तिः। ह्रदः नाम जलाशयः। केवलान्वयी, अन्वयमात्रव्याप्तिकं केवलान्वयी। यथा खडः अभिधेयः प्रमेयत्वात् पडवत्। अत्र प्रमेयत्वाभिधेयत्वयोः व्यतिरेकव्याप्तिः नास्ति, सर्वस्यापि प्रमेयत्वात् अभिधेयत्वात् च। केवलव्यतिरेकी, व्यतिरेकमात्रव्याप्तिकं केवलव्यतिरेकी। यथा पृथिवीतरेभ्यः भिद्यते गन्धवत्वात्। पृथिवी इतरेभ्यः भिद्यते गन्धवत्वात्। यदि इतरेभ्यः न भिद्यते न तद्गन्धवत्। यथा जलं न च इयं तथा, तस्मात् न तथेति। अत्र यद्गन्धवत् तदितरभिन्नम् इत्यन्वयदृष्टान्तः नास्ति, पृथ्वीमात्रस्य पक्षत्वात्। पक्षः सन्दिग्धसाध्यवान् पक्षः। यथा धूमवत्वे हेतौ पर्वतः, सपक्षः। निश्चितसाध्यवान् सपक्षः। यथा तत्रैव महानसम्, अर्थात्
धूमवह्नि अनुमाने यथा महानसे यथा धूमः भवति, यत्र धूमः भवति तत्र अग्निः अपि निश्चयेन भवति। विपक्षः निश्चितसाध्य अभाववान् विपक्षः, यथा तत्रैव महाह्रदः। यतोहि जलाशये महाह्रदे धूमः अपि न भवति, अतः वह्निः अपि न भवति, तत्तु निश्चितः अस्ति। हेत्वाभासाः सव्यभिचार विरुद्ध सत्प्रतिपक्ष असिद्ध बाधिताः पञ्च हेत्वाभासाः। सव्यभिचारः अनैकान्तिकः, सः त्रिविधः। साधारण असाधारण अनुपसंहारिभेदात्। साधारणः यत्र साध्य अभाववत् वृत्तिः, साधारणः अनैकान्तिकः। यथा पर्वतः वह्निमान् प्रमेयत्वात् इति। तत्र प्रमेयत्वस्य वन्यभाववति हृदे विद्यमानत्वात्। असाधारणः सर्वसपक्षविपक्षव्यावृत्तः पक्षमात्रवृत्तिः असाधारणः। यथा शब्दः नित्यः शब्दत्वात् इति। शब्दत्वं हि सर्वेभ्यः नित्येभ्यः अनित्येभ्यः च व्यावृत्तं शब्दमात्रवृत्ति। अनुपसंहारि अन्वयव्यतिरेकी दृष्टान्तरहितः अनुपसंहारि। यथा सर्वम् अनित्यं प्रमेयत्वात् इति। अत्र सर्वस्यापि पक्षत्वात् दृष्टान्तः नास्ति, सपक्षः विपक्षः नास्ति। विरुद्धः साध्य अभावव्याप्तः हेतुः विरुद्धः। यथा शब्दः नित्यः कृतकत्वात् इति। कृतकत्वं नाम जनकत्वम्। यदि जन्म भवति चेत् तद् नित्यं न भवति, जन्म भवति चेत् तस्य नाशः अपि भवति खलु। अत्र कृतकत्वं हि नित्यत्व अभावेन अनित्यत्वेन व्याप्तम्। सत्प्रतिपक्षः यस्य साध्य अभावसाधकं हेत्वनन्तरं विद्यते सः सत्प्रतिपक्षः। यथा शब्दः नित्यः श्रावणत्वात् शब्दत्ववत्। शब्दः अनित्यः कार्यत्वात् खडवत्। अत्र एकत्र एव शब्दः नित्यः अस्ति इति, शब्दः अनित्यः अस्ति इति च वदति। अतः सत्प्रतिपक्षः हेत्वाभासः। असिद्धभेदाः असिद्धः त्रिविधः। आश्रयासिद्धः, स्वरूपासिद्धः, व्याप्यत्वासिद्धः चेति। आश्रयासिद्धः यथा गगनारविन्दं सुरभिः अरविन्दत्वात् सरोजारविन्दवत्। अत्र गगनारविन्दमाश्रयः स च नास्त्येव। गगने अम्बरे तत्र किं पङ्कजं न भवति खलु, अतः आश्रयः एव नास्ति। स्वरूपासिद्धो यथा शब्दः गुणः चाक्षुषत्वात्। अत्र चाक्षुषत्वं शब्दे नास्ति, शब्दस्य श्रावणत्वात्। शब्दः नेत्रेण एव न गृह्यते, श्रोत्रेन्द्रियेण एव गृह्यते। व्याप्यत्वासिद्धः सोपाधिकः हेतुः व्याप्यत्वासिद्धः। साध्यव्यापकत्वे सति साधन अव्यापकत्वम् उपाधित्वम्। साध्यसमानाधिकरण अत्यन्त अभाव अप्रतियोगित्वं साध्यव्यापकत्वं।
इष्ट अत्यंत अभाव प्रतियोगित्वं साधनाव्यापकत्वं यथा पर्वतः धूमवान् वह्निमत्वात् इत्यत्र आर्द्रेन्धनसंयोगः उपाधिः तथा हि यत्र धूमः तत्र आर्द्रेन्धनसंयोगः इति साध्यव्यापकत्वं यत्र वह्निः तत्र आर्द्रेन्धनसंयोगः नास्ति अयोगोलके आर्द्रेन्धनसंयोग अभावादिति साधना अव्यापकत्वम् एवं साध्यव्यापकत्वे सति साधना अव्यापकत्वात् आर्द्रेन्धनसंयोगः उपाधिः सोपाधिकत्वात् वह्निमत्वं व्याप्यत्व असिद्धम् बाधितः यस्य साध्य अभावः प्रमाणान्तरेण निश्चितः सः बाधितः यथा वह्निः अनुष्णः द्रव्यत्वादिति अत्र अनुष्णत्वं साध्यं तदभावः उष्णत्वं स्पर्शनप्रत्यक्षेण गृह्यते इति बाधितत्वं स्पर्शनं त्वगिन्द्रियेण प्रत्यक्षज्ञानमस्ति अग्निस्पर्शने उष्णं भवति इति तर्हि वह्निः अनुष्ण अस्ति इति अनुमानेन वक्तुं न शक्यते अतः तत्र बाधितः उपमानप्रमाणम् उपमानम् उपमिति करणम् उपमानम् उपमितिः संज्ञासक्तिसम्बन्धिज्ञानम् उपमितिः तत्करणं सादृश्यज्ञानम् अतिदेशवाक्यार्थस्मरणम् अवान्तरव्यापारः तथा हि कश्चित् गवयशब्दवाच्यः गवयशब्दवाच्यं पदार्थम् अजानन् कुतश्चित् आरण्यकपुरुषात् गोसदृशः गवयः इति श्रुत्वा वनं गत्वा वाक्यार्थं स्मरन् गोसदृशं पिण्डं पश्यति तदनन्तरम् असौ अयं गवयशब्दवाच्यः इति उपमितिः उत्पद्यते सादृश्यज्ञानेन शब्दप्रमाणं शब्दः आप्तवाक्यं शब्दः आप्तः कः आप्तस्तु यथार्थवक्ता वाक्यं नाम किं वाक्यं पदसमूहः यथा गामानय इति तत्र वैयाकरणानां मध्ये वाक्यं नाम तदपि पदसमूहमेव वाक्यं सर्वत्र पदसमूहः एव पदं शक्तं पदम् अत्र भेदः वर्तते नैयायिकानां मध्ये पदं शक्तं भवति किन्तु वैयाकरणानां मध्ये सुप्तिङन्तं पदम् अतः तत्र प्रश्नमध्ये प्रश्नः तत्र ऐच्छिक उत्तराणि दत्तानि वर्तन्ते तत्र सम्यक् श्रद्धा देया शक्तिः नाम का अस्मात् पदात् अयमर्थः बोधव्यः इति ईश्वरसङ्केतः शक्तिः वाक्यभेदाः वाक्यं द्विविधं वैदिकं लौकिकं च वैदिकम् ईश्वरोक्तत्वात् सर्वमेव प्रमाणं लौकिकं तु आप्तोक्तं प्रमाणम् अन्यत् अप्रमाणम् शब्दज्ञानं वाक्यार्थज्ञानं शब्दज्ञानं तत्करणं तु शब्दः वाक्यार्थज्ञानहेतवः आकाङ्क्षा योग्यता सन्निधिः च वाक्यार्थज्ञाने हेतुः एतेषां विषये अहं तु पूर्वमेव उक्तवती शाब्दबोधप्रक्रियायां तर्हि इतः परम् इतोपि गुणान् सन्ति तद्विषये तेषां विषये श्वः पठामः धन्यवादः।